சுரமயாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய த்ரீமூர்த்திய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய சர்வஜாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய பரமாத்மீ ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய சோம சூரிய அக்னிலோச்சனாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய அபிஷேக ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய யஜ்ஞாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய சோமாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய பஞ்சவக்ராய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய சதா சிவாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நமோ சோமநாதாய ஓம் ஹ்ரீ நம சதா சிவாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய விஸ்வேஸ்வராய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய வீரபத்ராய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய துர்தர்ஷாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய கிரிஜாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய கிரீஷாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய அனகாய ஓம் ஹ்ரீ நம சிவ நம சிவாய நம சோமநாதாய भुजङ्गभूषणाय ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय भद्राय ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय गिरिजन्मने ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय कृत्तिवासदेन ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय पुराराधेन ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय भगवते ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय प्रपदादिवाय ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय तत्किन्याय ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय जगद्गुरुवे ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय व्योमकेशाय ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय महासेनजनकाय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय चारु विक्रमाय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय भूतपदे नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय स्थानवे नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय अयर्बुद्ध्याय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय दिगंबराय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय अष्टमूर्तिये नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय सात्विकाय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय शुद्ध विग्रहाय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः शाश्वताय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः अजाय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः पशुपते नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः देवाय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः अव्ययाय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः हरये नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः गगनेत्रपदे नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय अव्यक्ताय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः दक्षात्वरहराय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय हराय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय ऊर्ध्वसन्तपदे नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय अव्यक्ताय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय सहस्राक्षाय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः सहस्रपदे नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः अभवत्प्रदाय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः अनंताय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः दारुणाय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः परमेश्वराय नमः ओम ह्रीं नमः शिव नमः शिवाय नमः सोमनाथाय नमः। श्री साम्बसदासने पादराम पूजयामि। எல்லாருக்கும் வந்து ஜபம் பண்ணீங்களா? ஒழுங்கா சந்தேகமா? இல்லை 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 சரியா பண்ணீங்களா? இல்லை ஒரு மாலை பண்ணுங்க, ஒரே ஒரு மாலை, இல்லை ஒரு மாலை பூ போட்டே பண்ணுங்க. பூ போட்டுட்டே பண்ணுங்க. வேணாம், பூ ஜபம் மட்டும் பண்ணுங்க, ஒரு மாலை. தள்ளி வைங்களா? ம். চ্যানেল। ஒரு நாள் இருக்கு. சரியா நம்ம 6 மணிக்கு கரெக்டாக இதுதான் மெயின். ஏன்னா செப்டம்பர் மாதம் நம்ம இருக்கும். 6 o'clock sunset. Recording cut பண்ணிட்டோமா? ரெக்கார்டிங் கட் பண்ணிட்டோமா? கட் பண்ணேன்.